ॐ श्रौत्रार्हन्ति चणैरोण्यैर्महर्षिभिर्हरतिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्ययाथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते आत्मनेपदप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे तत्र 20 पाठः गतपाठः प्रवृत्तः। अस्मिन् 20 पाठे तत्र वयं णेरणौ यत्कर्मणौ चेत् सकर्तानाध्याने इति सूत्रस्थं विचारं कृतवन्तः। तत्र आदौ तावत् नाम विगतपाठे तु अस्माभिः तत्र दर्शयते भवः इति उदाहरणं दृष्टं। तत्र चतस्रः दशाः दृष्टाः अथवा अवस्थाः दृष्टाः। भिन्नभिन्न अवस्थाभिः तत्र अन्तिमा अवस्था या भवति सा अवस्था सूत्रस्य उदाहरणं भवति इति तत्र ज्ञातं। तत्रैव उदाहरणान्तरमपि तत्र स्वीकृतम्। आरोहयते हस्ति इत्यपि उदाहरणम् इति च तत्र उक्तं। तत्र आरोहन्ति हस्तिनं हस्तिपकाः इति प्रथमा अवस्था भवति। तस्याः अर्थः न्यग्भावयन्ति इत्यर्थः, नाम नीचीकुर्वन्ति इति भावः। ततः आरोहति हस्ति न्यग्भवति इति द्वितीया अवस्था तत्र भवति इत्युक्तं। ततः णिच् भवति, अतः आरोहयन्ति हस्तिपकाः इति तृतीया अवस्था भवति। तस्य अर्थः आरोहन्ति इत्येव अर्थः तत्र भवति। सर्वे विचाराः पूर्वदेव। ततः आरोहयते अर्थात् न्यग्भवति इत्यर्थः, नाम हस्ति स्वयमेव तत्र न्यग् भवति, नाम नीची भवति तेषाम् आरोहणार्थम् इति चापि तत्र अस्माभिः दृष्टम् उदाहरणं। ततः निवृत्तप्रेषणात् धातोः प्राकृते अर्थे णिजपि णिजिष्यते इति, नाम तत्र प्रेषणांशत्यागपक्षे अयं विचारः। ततः तत्र अध्यारोपितप्रेषणपक्षम् आश्रित्य तत्र अपि आश्रित्यापि विचारः कृतः। अतः तत्र मूले उक्तं यद्वा पश्यन्ति आरोहन्ति इति प्रथमकक्ष्या प्राग्वत्। ततः कर्मण एव हेतुत्वारोपान् णिच् दर्शयति भवः आरोहयति हस्ति पश्यतः आरोहतश्च प्रेरयति इति अर्थः। ततः णिज्भ्यां तत्प्रकृतिभ्यां च उपात्तयोः द्वयोः अपि प्रेषणयोः त्यागे दर्शयते आरोहयते इति उदाहरणम्। अर्थस्तु प्राग्वदेव भवति इत्युक्तं। तदनन्तरम् अस्मिन् पक्षे द्वितीयकक्ष्यायां नतं समानक्रियात्वाभावात् णिजर्थस्य आधिक्यात् अनाध्याने तद् इति, नाम आरोहयते हस्ति इति एतद् उदाहरणं दृष्ट्वा ततः परं तत्र प्रत्युदाहरणं दृष्टम्। अनाध्याने किं स्मरति वनगुल्मं कोकिलः स्मरयति वनगुल्मः। अत्र आध्यानार्थः गम्यमानः वर्तते इति कृत्वा स्मरयते वनगुल्मः इति न भवति, अपि तु स्मरयति वनगुल्मः इति स्मरयति इति परस्मैपदत्वमेव भवति। यतः आध्यानार्थः अत्र वर्तते। णेरणौ इति सूत्रस्य प्रवृत्तिस्तु अनाध्याने अर्थे एव भवति इति तत्र प्रत्युदाहरणमुखेन अस्माभिः स्पष्टता कृता। किञ्च एतत् प्रत्युदाहरणसम्बद्धाः व्याख्यायाम् उक्ताः विचाराः अपि तत्र अस्माभिः पठिताः। ततः उक्तम् उत्कण्ठापूर्वकस्मृतौ विषयो भवति इत्यर्थः इति तत्र प्रत्युदाहरणस्य इतोपि विचारः कृतः। अपि च तत्र दर्शयते आरोहयते
इत्यनयोः द्वयोः अपि क्रियापदयोः रूपाणि तत्र अस्माभिः सर्वेषु लकारेषु उक्तानि। तदनन्तरं भीष्म्योर्हेतुभये इति अग्रे सूत्रं पठितं, परन्तु इदं सूत्रं तु अस्माभिः पूर्वमेव पठितमिति तस्य स्मारणं कृतम्, उक्तं च व्याख्यातं। नाम इदं सूत्रं पूर्वमेव अस्माभिः व्याख्यातं वर्तते। तत्र तदेव नाम भीषयति भाययति इत्यादीनां क्रियाणां यदा चर्चा जाता तदा तत्र इदम् अस्माभिः णिच् प्रकरणे पठितमासीत्। तदनन्तरम् अस्माभिः सूत्रं पठितं गृधिवञ्चोः प्रलम्भने इति। अस्य सूत्रस्य अर्थः दृष्टः। प्रतारणे अर्थे अण्यन्ताभ्यां गृधिवञ्चिभ्यां पूर्ववत् आत्मनेपदप्रत्ययः भवति। प्राग्वत् नाम आत्मनेपदप्रत्ययो भवति इति भावः। तत्र माणवकं गर्धयते वञ्चयते वा इति तत्र उदाहरणद्वयं दृष्टं, सर्वेषु लकारेषु रूपाणि चोक्तानि। प्रत्युदाहरणमपि यत्र दृष्टं, प्रत्युदाहरणद्वयं दृष्टं। प्रलम्भने किं श्वानं गर्धयति, अभिकाङ्क्षाम् अस्य उत्पादयति इत्यर्थः। ततः अहिं वञ्चयति वर्जयति इत्यर्थः। अत्र प्रतारणार्थः नास्ति इति कृत्वा आत्मनेपदत्वमपि न भवति, परस्मैपदत्वमेव भवति इति तत्र उक्तम्। अपि च प्रत्युदाहरणपक्षत्वेनापि परस्मैपदे वञ्चयति, गर्धयति, वञ्चयति इत्यादीनि रूपाणि सर्वेषु लकारेषु अस्माभिः सूक्तानि। तदनन्तरं पूर्वं पठितं लियस्सम्माननशालीनीकरणयोश्च इति यत् सूत्रं, तत्सूत्रम् अपि स्मारयता अत्र ग्रन्थकारेण उक्तं यत् इदम् अस्माभिः पूर्वं पठितं। जटाभिर्लापयते इत्यादि प्रयोगाणां सिद्धिवेलायां तत्र ण्यन्तप्रकरणे पूर्वम् इदं सूत्रम् अस्माभिः पठितम्। अतः अस्य सूत्रस्य लापयते इत्यादि रूपाणि अपि पूर्वमेव उक्तानि सन्ति इति कृत्वा एतस्य सूत्रस्य पुनः अस्माभिः अत्र पठनं न कृतं, केवलं स्मरणं तु कृतं। तदनन्तरं मिथ्योपपदात् क्रियोऽभ्यासे इति तत्र सूत्रम् अस्माभिः पठितम्। अस्य सूत्रस्य तत्र अर्थः दृष्टः। तत्र वस्तुतः व्याख्यायाम् अस्य अर्थः उक्तः, मूले तु शेषपूरणेन एव सूत्रार्थः अत्र कृतः। तत्र नाम अभ्यासवृत्तेः मिथ्याशब्दोपपदकात् क्रियः आत्मनेपदप्रत्ययो भवति इति अस्य सूत्रस्य अर्थः अस्माभिः दृष्टः। उदाहरणं दृष्टं, पदं मिथ्याकारयते, तस्य अर्थोऽपि दृष्टः। स्वरादिदुष्टम् असकृत् उच्चारयति इत्यर्थः। नाम स्वरदोषं पुरस्कृत्य अथवा स्वरदोषयुक्तं पदं पुनः पुनः उच्चारयति, असकृत् अर्थात् पुनः पुनः उच्चारयति इति अर्थः भवति इति। ततः कारयते, कारयेते, कारयन्ते इत्यादीनि सर्वाणि अपि रूपाणि अस्माभिः सर्वेष्वपि लकारेषु तत्र उक्तानि। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। स्मरयतीव न गुल्मः इति तत्र उक्तं प्रत्युदाहरणमिदं। निवृत्तप्रेषणत्वे चतुर्थकक्ष्यैषा अध्यारोपितप्रेक्षणपक्षे तु तृतीयकक्ष्येति बोध्यम्। स्मृ आध्याने इति घाटादिकत्वेन मित्वात् ह्रस्वः विस्तरस्त्वत्र प्रौढमनोरमा शब्दरत्नशब्देन्दुशेखरेषु अनुसन्धेयः। नाम अणेरणौ इति सूत्रे इतोपि विस्तरेण विचाराः कृताः वर्तन्ते।
अस्तु, तदनन्तरं व्याख्यायाम् अस्माभिः दृष्टं ग्रथिमञ्चोः प्रलम्भनं प्रतारणम् इति मत्वा आह प्रतारणे अर्थे इति प्राग्वदिति आत्मनेपदमित्यर्थः धातूनामनेकार्थकत्वात् अनयोः प्रतारणे वृत्तिः मिथ्योपपदात् अभ्यासवृत्तेर्मिथ्याशब्दोपपदकात् क्रियः आत्मनेपदमित्यर्थः इति एतावत् पर्यन्तः व्याख्याभागः अस्माभिः गते पाठे पठितः। अयम् अस्मत्क्रमे 20तमः पाठः तिङन्ते आत्मनेपदप्रकरणस्य प्रवृत्तः अभूत्। अधुना तावत् अग्रिमस्य पाठस्य आरम्भः अस्मत्क्रमे भवति। अग्रिमः पाठः अयम् अस्मत्क्रमे 21तमः पाठः तिङन्ते आत्मनेपदप्रकरणस्य आरब्धो भवति। ततः अग्रे कः विचारः प्रवर्तते ग्रन्थे तत् पश्यामः। तत्र मिथ्योपपदात् क्रियोऽभ्यासे इति सूत्रे प्रत्युदाहरणविचारः इदानीं कर्तव्यः वर्तते। मिथ्योपपदात् किम्? उदाहरणे अस्माभिः मिथ्या इति उपपदं दृष्टं खलु। पदं मिथ्या कारयते, तत्र मिथ्या इति अव्ययभूतं पदम् अस्ति। सम्यक्। ततः यदि अस्य मिथ्या इति उपपदस्य प्रयोगः नास्ति तर्हि तु पदं सुष्ठु कारयति इत्येव तत्र उदाहर्तव्यम्। सम्यक्। नाम आत्मनेपदविधानं न कर्तव्यं, परस्मैपदविधानमेव भवति इति भावः। तस्य अर्थः अपि मूले उच्यमानः अस्ति। नैव, अग्रे तु भिन्नं प्रत्युदाहरणं उपस्थाप्यमानं वर्तते। अस्तु, तर्हि आदौ कारयति इत्येतस्य उदाहरणम् इत्येतानि रूपाणि णिन्तत्वेन वदामः। तत्र लटि कारयति, कारयतः, कारयन्ति, कारयसि, कारयथः, कारयथ, कारयामि, कारयावः, कारयामः। लिटि कारयाञ्चकार, तत्र विक्रीलिटि कारयाञ्चकार, कारयाञ्चक्रतुः, कारयाञ्चक्रुः, कारयाञ्चकर्थ, कारयाञ्चक्रतुः, कारयाञ्चक्र, कारयाञ्चकार, कारयाञ्चकृव, कारयाञ्चकृम। भूयिलिटि कारयां बभूव, कारयां बभूवतुः, कारयां बभूवुः, कारयां बभूविथ, कारयां बभूवथुः, कारयां बभूव, कारयां बभूव, कारयां बभूविव, कारयां बभूविम। ततः असिलिटि कारयामास, कारयामासतुः, कारयामासुः, कारयामासिथ, कारयामासथुः, कारयामास, कारयामास, कारयामासिव, कारयामासिम। लुटि कारयिता, कारयितारु, कारयितारः, कारयितासि, कारयितास्थः, कारयितास्थ, कारयितास्मि, कारयितास्वः, कारयितास्मः। लृटि कारयिष्यति, कारयिष्यतः, कारयिष्यन्ति, कारयिष्यसि, कारयिष्यथः, कारयिष्यथ, कारयिष्यामि, कारयिष्यावः, कारयिष्यामः। लोटि कारयतु, कारयतात्, कारयतां, कारयन्तु, कारय, कारयतात्, कारयतं, कारयत, कारयाणि, कारयाव, कारयाम। लङि अकारयत्, अकारयताम्, अकारयन्, अकारयः, अकारयतम्, अकारयत, अकारयम्, अकारयाव, अकारयाम। विधिलिङि कारयेत्, कारयेतां, कारयेयुः, कारयेह, कारयेतं, कारयेत, कारयेयं, कारयेव, कारयेम। आशीर्लिङि कार्यात्, कार्यास्तां, कार्यासुः, कार्याः, कार्यास्तं, कार्यास्त, कार्यासं, कार्यास्व, कार्यास्म। लुङि अकारयिष्ट, अकारयिष्ट, अकारयिषाताम्, अकारयिषत, नैव अकारयीत, अकार
इष्टाम् अकार इषुः अकार ईः अकार इष्टम् अकार इष्ट अकार इषम् अकार इष्व अकार इष्म तथा लुङि लुङि तु अचीकरत् अची एवं रूपाणि भवेयुः खलु मया अशुद्धानि उच्यमानानि सन्ति वा इति एवं तदेव अचीकरत् अचीकरताम् अचीकरन् अचीकरः अचीकरतम् अचीकरत अचीकरम् अचीकराव अचीकराम लृङि अकारयिष्यत् अकारयिष्यताम् अकारयिष्यन् अकारयिष्यः अकारयिष्यतम् अकारयिष्यत अकारयिष्यम् अकारयिष्याव अकारयिष्याम इति इमानि अत्र रूपाणि भवन्ति। अग्रे कथयति तत्र मूले अभ्यासे किं सकृत्पदं मिथ्या करोति एवं खलु नाम इदमत्र असकृत् नाम पुनः पुनः न करोति सकृत् एकवारमेव करोति अतः पुनः पुनः अत्र पदं मिथ्या न कुर्वन्नस्ति इति कृत्वा नाम तादृशः अभ्यासः नाम अभ्यासः अत्र न जायमानः अस्ति अभ्यासः नाम असकृत्वम् अत्र विवक्षितं वर्तते अतः सकृत्पदं मिथ्या कारयति अत्र अभ्यासः नास्ति इति कृत्वा आत्मनेपदत्वमपि न भवति परस्मैपदत्वमेव भवति रूपाणि तु यथा पूर्वं तद्वदेव सम्यक्। अग्रे किं कथयति ग्रन्थकारः इति पश्यामः इति चेत् कथयति स्वरितञ्यतः कर्तृभिप्राये क्रियाफले इति इदं सूत्रम् अस्माभिः पूर्वं पठितं वर्तते। उदाहरति यजते सुनुते एवं खलु कर्तृभिप्रायं क्रियाफलं यदि भवति तदा आत्मनेपदमेव यदि परगामी क्रियाफलं भवति तदा तु यजति सुनोति इत्यादीनि रूपाणि अत्र भवन्ति। इमानि सर्वाणि अपि रूपाणि अस्माभिः पूर्वमुक्तानि सन्ति। यजधातोः यजते यजेते यजन्ते यजति यजतः यजन्ति इत्यादीनि सर्वाणि अपि रूपाणि अस्माभिः पूर्वम् उक्तानि वर्तन्ते अतः पुनः इमानि रूपाणि वक्तव्यानि इति नास्ति यतः यजधातुः बहुवादिकः भवति वादिगणे एव उभयथापि रूपाणि उक्तान्यासन् इति भावः। ततः सुनुते सुन्वाते सुन्वते इत्यादीनि सुनोति सुनुतः सुन्वन्ति इत्यादीनि च सर्वाण्यपि रूपाणि अस्माभिः पूर्वमेव उक्तानि वर्तन्ते पुनः वक्तव्यानि इति न सन्ति। प्रत्युदाहरणविचारम् अत्र कुर्वन्नस्ति कथयति कर्तृभिप्राये किं ऋत्विजो यजन्ति सुन्वन्ति अत्र क्रियाफलं कर्तृभिः नाम कर्तृगामी नास्ति ऋत्विजः ये सन्ति तद्गामी एव अत्र क्रियाफलं वर्तते एवं खलु अतः कृत्वा एव प्रकृते परस्मैपदप्रत्ययोऽपि न भवति यजन्ति सुन्वन्ति इति क्षन्तव्यम् आत्मनेपदप्रत्ययोऽपि न भवति यजन्ति सुन्वन्ति इत्यादीनि रूपाणि एव प्रकृते नाम परस्मैपदीनि रूपाणि एव अत्र भवन्ति इति भावः। समीचीनम् इति एषा व्यवस्था पूर्वं पठितैव अस्ति केवलं स्मारणम् अत्र वर्तते तावदेव यतः सूत्रक्रमानुरोधः अत्र दीक्षितेन लक्षितः वर्तते नाम क्रमेण सर्वाणि सूत्राणि आत्मनेपदप्रकरणस्य व्याख्यायमानानि सन्ति इति कृत्वा तत्र मध्ये यानि सूत्राणि पूर्वं पठितानि सन्ति तानि स्मारयन्नस्ति तावदेव। अग्रे सूत्रं भवति अपाद्वदः इति सूत्रे अपाद् इति पञ्चम्यन्तम् एकं पदं भवति वदः इति च अपरं पदं भवति पञ्चम्यन्तमेव पञ्चमीभक्तेः एकवचनान्तमिदं भवति। तत्र कथयति मूले तु उदाहरणमेव उपस्थापयति व्याख्याता सूत्रार्थं कथयति अपपूर्वात् वदधातोः आत्मनेपदमित्यर्थः एवं खलु यथा तत्र
अनुदात्तङ्गित आत्मनेपदमित्यतः आत्मनेपदमित्यनुवर्तते इति कृत्वा उदाह्रियते। न्यायम् अपवदते इति मूले न्यायम् अपवदते व्याख्याता कथयति वदनेन निरस्यति इत्यर्थः। एवं खलु, नाम न्यायस्य अपवादं करोति इति भावः, अथवा निरस्यति नाम न्यायं मुखात् निष्कासयति इति भावः। अग्रे कथयति किमिह वचनं न कुर्यान् नास्ति वचनस्य अतिभारः इति न्यायात्। एतत् न्यायः नाम क्वचित् स्मृतिवचनं वा अथवा शास्त्रवचनं द्रष्टव्यं, शास्त्रान्तरवचनं। किमिह वचनं न कुर्यात् नास्ति वचनस्य अतिभारः द्रष्टव्यम्। अस्याः पङ्क्तेः स्वारस्यं द्रष्टव्यं, क्वत्या एषा पङ्क्तिः इति। न्यायम् अपवदते नाम न्यायस्य अपवादं कथयति। व्याख्यात्रा उक्तं वदनेन निरस्यति, एवं खलु। तर्हि न्यायस्य कश्चन अपवादः नाम अन्यायः वा इति तु अर्थः प्रायः न स्यात्, एवं खलु। किमिह वचनं न कुर्यान् नास्ति वचनस्य अतिभारः इति न्यायस्तु अन्वेष्टव्यः, मृग्यः। अस्तु, वयं सद्यः उदाहरणानि वदामः। तत्र अपवदते, अपवदेते, अपवदन्ते, अपवदसे, अपवदेथे, अपवदध्वे, अपवदे, अपवदावहे, अपवदामहे इति। अपोदे, अपोदाते, अपोदिरे, अपोदिषे, अपोदाथे, अपोदिध्वे, अपोदे, अपोदिवहे, अपोदिमहे लुटि। अपवदिता, अपवदितारौ, अपवदितारः, अपवदितासे, अपवदितासाथे, अपवदिताध्वे, अपवदिताहे, अपवदितास्वहे, अपवदितास्महे लृटि। अपवदिष्यते, अपवदिष्येते, अपवदिष्यन्ते, अपवदिष्यसे, अपवदिष्येथे, अपवदिष्यध्वे, अपवदिष्ये, अपवदिष्यावहे, अपवदिष्यामहे लोटि। अपवदताम्, अपवदेताम्, अपवदन्ताम्, अपवदस्व, अपवदेथाम्, अपवदध्वम्, अपवदै, अपवदावहै, अपवदामहै लङि। अपावदत, अपावदेताम्, अपावदन्त, अपावदथाः, अपावदेथाम्, अपावदध्वम्, अपावदे, अपावदावहि, अपावदामहि विधिलिङि। अपवदेत, अपवदेयाताम्, अपवदेरन्, अपवदेथाः, अपवदेयाथाम्, अपवदेध्वम्, अपवदेय, अपवदेवहि, अपवदेमहि। ततः आशीर्लिङ्गि। अपवदिशीष्ट, अपवदिशीयास्ताम्, अपवदिशीरन्, अपवदिशीष्ठाः, अपवदिशीयास्थाम्, अपवदिशीढ्वम्, अपवदिशीय, अपवदिशीवहि, अपवदिशीमहि। ततः लुङि। अपावदिष्ट, अपावदिशाताम्, अपावदिशत, अपावदिष्ठाः, अपावदिशाथाम्, अपावदिढ्वम्, अपावदिषि, अपावदिष्वहि, अपावदिष्महि। ततः लृङि। अपावदिष्यत, अपावदिष्येताम्, अपावदिष्यन्त, अपावदिष्यथाः, अपावदिष्येथाम्, अपावदिष्यध्वम्, अपावदिष्ये, अपावदिष्यावहि, अपावदिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे कथयति ग्रन्थकारः कर्तृभिप्राये इत्येव अपवदति इति। एवं खलु, नाम कर्तृभिप्राये गम्यमाने एव अप इत्यस्मात् वदधातोः आत्मनेपदं भवति। परगामी यदि क्रियाफलं वर्तते तदा तु परस्मैपदत्वमेव भवति इति भावः। अतः अपवदति इत्यादीनि परस्मैपदपक्षे अपि रूपाणि वयं वदामः। तत्र लटि अपवदति, अपवदतः, अपवदन्ति, अपवदसि, अपवदथः, अपवदथ, अपवदामि, अपवदावः, अपवदामः
लिटि अपोवाद अपोदतुः अपोदुः अपोवदिथ अपोदथुः अपोद अपोवाद अपोवद अपोदिप अपोदिम लुटि अपवदिता अपवदितारौ अपवदितारः अपवदितासि अपवदितास्थः अपवदितास्थ अपवदितास्मि अपवदितास्वः अपवदितास्मः। अपि च अपादवदः इत्यतः पूर्वं व्याख्यायाम् एषा पङ्क्तिः पठिता खलु अस्माभिः इतः ऊर्ध्वं णेरिति निवृत्तं, नाम इतः अग्रे णेः इत्येतस्य सम्बन्धः नास्ति इति। अस्तु, कुत्र स्मः? आम्, लृटि वदामः। प्रत्युदाहरणम् अपवदिष्यति अपवदिष्यतः अपवदिष्यन्ति अपवदिष्यसि अपवदिष्यत्थः अपवदिष्यथ अपवदिष्यामि अपवदिष्यावः अपवदिष्यामः। लोटि अपवदतु अपवदतात् अपवदताम् अपवदन्तु अपवद अपवदतात् अपवदतम् अपवदत अपवदानि अपवदाव अपवदाम। लङि अपावदत् अपावदताम् अपावदन् अपावदः अपावदतम् अपावदत अपावदम् अपावदाव अपावदाम। विधिलिङि अपवदेत् अपवदेताम् अपवदेयुः अपवदेः अपवदेतम् अपवदेत अपवदेयम् अपवदेव अपवदेम। आशीलिङि अपोद्यात् अपोद्यास्ताम् अपोद्यासुः अपोद्याः अपोद्यास्तम् अपोद्यास्त अपोद्यासम् अपोद्यास्व अपोद्यास्म। लुङि अपावदीत् अपवदीत् अतो हलादिर्लघोः अपावादीत् अपावदीत् अपावादिष्टाम् अपावदिष्टाम् अपावादिषुः अपावदिषुः अपावादीः अपावदीः अपावादिष्टम् अपावदिष्टम् अपावादिष्ट अपावदिष्ट अपावादिषम् अपावदिषम् अपावादिष्व अपावदिष्व अपावादिष्म अपावदिष्म इति इमानि रूपाणि अत्र भवन्ति। लृङि अपावदिष्यत् अपावदिष्यताम् अपावदिष्यन् अपावदिष्यः अपावदिष्यतम् अपावदिष्यत अपावदिष्यम् अपावदिष्याव अपावदिष्याम। इमानि रूपाणि भवन्ति। अग्रे कथयति णिचश्च। एतत् सूत्रं तु अस्माभिः पूर्वमेव पठितमस्ति। उभयपदित्वम् उभयपदविधानम् एतेनापि भवति। नाम कर्तृगामी क्रियाफलं चेत् आत्मनेपदं धातोः, परगामी क्रियाफलं चेत् परस्मैपदं धातोः विधीयते। अत्र तु आत्मनेपदप्रसङ्गः इति कृत्वा कारयते इति अण्यन्तात् कारयते इत्येव, नाम आत्मनेपदरूपमेव दीयमानम् अस्ति। परस्मैपदरूपमपि अत्र भवति कारयति। तानि इमानि रूपाणि सर्वाणि अपि कारयते कारयति इत्यादीनि अस्माभिः पूर्वमेव सूक्तानि वर्तन्ते इति एतावान् विशेषः एतत् सूत्रगतः भवति। ततः अग्रिमं सूत्रमधुना पठनीयं वर्तते। व्याख्याता इङ्गितं करोति समुदाङ्भ्यो मूलं पश्यामश्चेत् समुदाङ्भ्यो यमो ग्रन्थे इति अस्ति। सूत्रे समुदाङ्भ्यः इति एकं पदं भवति। इदं पदं पञ्चमी विभक्तेः बहुवचनान्तं भवति। द्वितीयं पदं भवति यमः इति अपि तत्र पञ्चम्यन्तमेव भवति। पञ्चमी विभक्तेः बहुवचनान्तं भवति। अग्रन्थे इति अग्रिमं पदं भवति। न ग्रन्थः अग्रन्थः अग्रन्थे इति सप्तम्यन्तं भवति। न तत्पुरुषसमासः अत्र भवति। समुदाङ्भ्यः इत्यत्रापि विग्रहः ज्ञेयः। सं च उत् च आङ् च समुदाङः तेभ्यः समुदाङ्भ्यः इत्येवम् अत्र रूपाणि भवन्ति। तत्र व्याख्याता कथयति सम उत आङ् एतत् पूर्वात् अग्रन्थविषयकात्, अग्रन्थे इत्युक्तं खलु, अग्रन्थविषयकाद् यमेः आत्मनेपदमित्यर्थः। यमधातोः आत्मनेपदं भवति इति भावः। तत्र
सम उपसर्गपूर्वकस्य यं धातोः रूपम् उच्यते व्रीहीन् संयच्छते इति। कोऽर्थः सङ्गृह्णाति इत्यर्थः, नाम सङ्ग्रहणं करोति इति भावः। अत्र रूपाणि वदामः। सम उपसर्गपूर्वकस्य आदौ रूपाणि वदामः, ततः अग्रिमं विषयम् अत्र द्रक्ष्यामः। तत्र लटि संयच्छते, संयच्छेते, संयच्छन्ते, संयच्छते, संयच्छेते, संयच्छध्वे, संयच्छे, संयच्छावहे, संयच्छामहे। ततः नाम इषुगमीयमाञ्छ इति स्मर्तव्यम्। ततः लटि उक्तानि लिटि वदामः। संयेमे, संयेमाते, संयेमिरे, संयेमिषे, संयेमे, संयेमाथे, संयेमिध्वे, संयेमे, संयेमिवहे, संयेमिमहे। लुटि संयन्ता, संयन्तारौ, संयन्तारः, संयन्तासे, संयन्तासाथे, संयन्ताध्वे, संयन्ताहे, संयन्तास्वहे, संयन्तास्महे। लृटि संयंस्यते, संयंस्येते, संयंस्यन्ते, संयंस्यसे, संयंस्येथे, संयंस्यध्वे, संयंसे, संयंस्यावहे, संयंस्यामहे। लोटि संयच्छतां, संयच्छेतां, संयच्छन्तां, संयच्छस्व, संयच्छेथां, संयच्छध्वं, संयच्छै, संयच्छावहै, संयच्छामहे। लङि समयच्छता, समयच्छेतां, समयच्छन्ता, समयच्छथाः, समयच्छेथां, समयच्छध्वं, समयच्छे, समयच्छावहि, समयच्छामहे। विधिलिङि संयच्छेता, संयच्छेयातां, संयच्छेरन्, संयच्छेथाः, संयच्छेयाथां, संयच्छेध्वं, संयच्छेय, संयच्छेवहि, संयच्छेमहि। ततः आशीर्लिङि संयंसीष्ट, संयंसीयास्तां, संयंसीरन्, संयंसीष्ठाः, संयंसीयास्थां, संयंसीढ्वं, संयंसीय, संयंसीवहि, संयंसीमहि। ततः लुङि समयंस्थ, समयंसातां, समयंसता, समयंसथाः, समयंस्थाः, समयंसेथां, समयंसध्वं, समयंसे, समयंसावहि, समयंसामहि। ततः लृङि समयंस्यता, समयंस्येतां, समयंस्यन्त, समयंस्यथाः, समयंस्येथां, समयंस्यध्वं, समयंसे, समयंस्यावहि, समयंस्यामहि। एवं खलु। ततः अग्रे पश्यामः। नाम इदानीं सम उद् इति अपि उपसर्गः अस्ति खलु, अतः तस्य उदाहरणमस्ति भारम् उद्यच्छते इति। कोऽर्थः उद्गृह्णाति इत्यर्थः, उद्ग्रहणं करोति इत्यर्थः, नाम उपरि उत्थापयति इति भावः। सम्यक्। रूपाणि वदामः। उद्यच्छते, उद्यच्छेते, उद्यच्छन्ते, उद्यच्छसे, उद्यच्छेथे, उद्यच्छध्वे, उद्यच्छे, उद्यच्छावहे, उद्यच्छामहे। लिटि उद्येमे, उद्येमाते, उद्येमिरे, उद्येमिषे, उद्येमाथे, उद्येमिध्वे, उद्येमे, उद्येमिवहे, उद्येमिमहे। सम्यक्। ततः लुटि उद्यन्ता, उद्यन्तारौ, उद्यन्तारः, उद्यन्तासे, उद्यन्तासाथे, उद्यन्ताध्वे, उद्यन्ताहे, उद्यन्तास्वहे, उद्यन्तास्महे। लृटि उद्यंस्यते, उद्यंस्येते, उद्यंस्यन्ते, उद्यंस्यसे, उद्यंस्येथे, उद्यंस्यध्वे, उद्यंस्ये, उद्यंस्यावहे, उद्यंस्यामहे। लोटि उद्यच्छताम्, उद्यच्छेताम्, उद्यच्छन्ताम्, उद्यच्छस्व, उद्यच्छेथाम्, उद्यच्छध्वम्, उद्यच्छै, उद्यच्छावहै, उद्यच्छामहै। लङि उदयच्छत, उदयच्छेताम्, उदयच्छन्त,
उदयच्छथाः उदयच्छेथाम् उदयच्छध्वम् उदयच्छे उदयच्छावहि उदयच्छामहि। ततः विधिनी उद्यच्छेत उद्यच्छेयाताम् उद्यच्छेरन् उद्यच्छेथाः उद्यच्छेयाथाम् उद्यच्छेध्वम् उद्यच्छेय उद्यच्छेवहि उद्यच्छेमहि। आशीर्लिङ्गि उदयंसीष्ट उदयंसीयास्ताम् उदयंसीर्न् उदयंसीष्ठाः उदयंसीयास्थाम् उदयंसीढ्वम् उदयंसीय उदयंसीवहि उदयंसीमहि। लुङि उदयंस्त उदयंसाताम् उदयंसदा उदयंस्थाः उदयंसाथाम् उदयंस्ध्वम् उदयंसी उदयंस्वहि उदयंस्महि इति उत्तमे स्यात् इति चिन्तयामि। पूर्वमपि परिष्करणीयं तर्हि। लृङि उदयंस्यत उदयंस्येताम् उदयंस्यन्त उदयंस्यथाः उदयंस्येथाम् उदयंस्यध्वम् उदयंस्ये उदयंस्यावहि उदयंस्यामहि। सम्यक्। अग्रे अस्ति उदाहरणं वस्त्रम् आयच्छते। इदम् आङः परतः यम् धातोः आत्मनेपदस्य इदम् उदाहरणं भवति। व्याख्याता कथयति वस्त्रम् आयच्छते इति कठ्यादौ निबध्नाति इत्यर्थः। कठ्यादौ इति वा कुड्यादौ इति वा, प्रायः कठ्यादौ इत्येव स्यात्। कठिशब्दस्तु द्रष्टव्यः मृग्यः कोशादिषु। अस्तु। अग्रे कथयति कर्तृभिप्राये इत्येव। परन्तु आदौ आयच्छते इत्यादीनि रूपाणि वक्तव्यानि खलु, तानि उक्त्वैव अग्रे वयम् अग्रे व्याख्यायाम् अग्रिमं विचारम् अथवा मूले वा द्रक्ष्यामः। अस्तु। तत्र लटि आयच्छते आयच्छेते आयच्छन्ते आयच्छसे आयच्छेथे आयच्छध्वे आयच्छे आयच्छावहे आयच्छामहे। लिटि आयेमे आयेमाते आयेमिरे आयेमिषे आयेमाथे आयेमिध्वे आयेमे आयेमिवहे आयेमिमहे। ततः लुटि आयन्ता आयन्तारौ आयन्तारः आयन्तासे आयन्तासाथे आयन्ताध्वे आयन्ताहे आयन्तास्वहे आयन्तास्महे। लृङि आयंस्यते आयंस्येते आयंस्यन्ते आयंस्यसे आयंस्येथे आयंस्यध्वे आयंस्ये आयंस्यावहे आयंस्यामहे। लोटि आयच्छताम् आयच्छेताम् आयच्छन्ताम् आयच्छस्व आयच्छेथाम् आयच्छध्वम् आयच्छै आयच्छावहै आयच्छामहै। लङि आयच्छता आयच्छेताम् आयच्छन्त आयच्छथाः आयच्छेथाम् आयच्छध्वम् आयच्छे आयच्छावहि आयच्छामहि। विधिनी आयच्छेत आयच्छेयाताम् आयच्छेरन् आयच्छेथाः आयच्छेयाथाम् आयच्छेध्वम् आयच्छेय आयच्छेवहि आयच्छेमहि। आशीर्लिङ्गि आयंसीष्ट आयंसीयास्ताम् आयंसीरन् आयंसीष्ठाः आयंसीयास्थाम् आयंसीढ्वम् आयंसीय आयंसीवहि आयंसीमहि। लुङि आयंस्त आयंसाताम् आयंसत आयंस्थाः आयंसाथाम् आयंस्ध्वम् आयंसि आयंस्वहि आयंस्महि। लृङि आयंस्यत आयंस्येताम् आयंस्यन्त आयंस्यथाः आयंस्येथाम् आयंस्यध्वम् आयंस्ये आयंस्यावहि आयंस्यामहि इति इमानि अत्र रूपाणि भवन्ति। ततः अग्रे उच्यते मूले अग्रन्थे किम् उद्यच्छति वेदम् कोऽर्थः अधिगन्तुम् उद्यमं करोतीत्यर्थः। सम्यक्। उद्यच्छति इत्यादीनि रूपाणि अपि कथयामः। तत्र लटि उद्यच्छति उद्यच्छतः उद्यच्छन्ति उद्यच्छसि उद्यच्छथः उद्यच्छथः उद्यच्छामि उद्यच्छावः उद्यच्छामः। लिटि उद्ययाम उद्येमतुः उद्येमुः उद्येमिथ उद्येमथुः उद्येम उद्ययाम उद्ययम उद्येमिव उद्येमिम। लुटि
उद्यन्ता उद्यन्तारो उद्यन्तारः उद्यन्तासि उद्यन्तास्थः उद्यन्तास्थ उद्यन्तास्मि उद्यन्तास्वः उद्यन्तास्मः लृटि उद्यंस्यति उद्यंस्यतः उद्यंस्यन्ति उद्यंस्यसि उद्यंस्यथः उद्यंस्यथः उद्यंस्यामि उद्यंस्यावः उद्यंस्यामः लोटि उद्यच्छतु उद्यच्छतात् उद्यच्छताम् उद्यच्छन्तु उद्यच्छ उद्यच्छतात् उद्यच्छतम् उद्यच्छता उद्यच्छानि उद्यच्छाव उद्यच्छाम लङि उदयच्छत् उदयच्छताम् उदयच्छन् उदयच्छः उदयच्छतम् उदयच्छता उदयच्छम् उदयच्छाव उदयच्छाम विधिनि उद्यच्छेत् उद्यच्छेताम् उद्यच्छेयुः उद्यच्छेः उद्यच्छेतम् उद्यच्छेत उद्यच्छेयम् उद्यच्छेव उद्यच्छेम आशिलिङि उद्यम्यात् उद्यम्यास्ताम् उद्यम्यासुः उद्यम्याः उद्यम्यास्तम् उद्यम्यास्त उद्यम्यासम् उद्यम्यास्व उद्यम्यास्म लुङि उदयंसीत् उदयंसिष्टाम् उदयंसिषुः उदयंसीः उदयंसिष्टम् उदयंसिष्ट उदयंसिषम् उदयंसिष्व उदयंसिष्म लृङि उदयंस्यत उदयंस्ये उदयंस्यत् उदयंस्यताम् उदयंस्यन् उदयंस्यः उदयंस्यतम् उदयंस्यत उदयंस्यम् उदयंस्याव उदयंस्याम इमानि रूपाणि भवन्ति। अग्रे व्याख्यातः कथयति कर्तृभिप्राये इत्येवेति मूले उक्तं खलु कर्तृभिप्राये इत्येव नाम स्वरितञ्यतः कर्तृभिप्राये क्रियाफले इत्यतः कर्तृभिप्राये इत्येतस्य प्रकृते सम्बन्धः अस्त्येव इति भावः। व्रीहीन् संयच्छति सम्यक् नाम कर्तृभिप्राये एव आत्मनेपदम् एतेन विधीयते केन समुदाङ्भ्यो यमो ग्रन्थे एवं खलु तत्र अग्रन्थार्थोऽपि वर्तते परन्तु क्रियाफलं परगामी अस्ति यदि तर्हि तत्र परस्मैपदप्रत्यय एव भवति इति भावः सम्यक् अतः संयच्छति इत्यादीनि एव रूपाणि भवन्ति। व्याख्यातः कथयति व्रीहीन् संयच्छति इति परार्थं सङ्गृह्णाति इत्यर्थः। परार्थम् इति तत्र अनुस्वारः न दृश्यते मम टीकायां भवतामपि सः दोषः अस्ति चेत् योजयन्तु। परार्थं सङ्गृह्णाति इत्यर्थः एवं खलु कथयति अग्रे आङो यमः नः इत्येव सिद्धे सत्यं पूर्वमपि रूपाणि उक्तानि खलु आङ् पूर्वकत्वात् आङ्ग्रहणं सकर्मकार्थं तस्य अकर्मकादेव प्रत्यरिति बोध्यं नाम आङो यमः नः इति तु अकर्मकस्य एव विषयः आसीत् तत्र सकर्मकार्थमेव भवतु इत्येतदर्थम् आङः ग्रहणं प्रकृते कृतं वर्तते इति भावः। अस्तु संयच्छति इत्यादीनि रूपाणि वदामः। संयच्छति संयच्छतः संयच्छन्ति संयच्छसि संयच्छतः संयच्छतः संयच्छामि संयच्छावः संयच्छामः लिटि संययाम संयेमतुः संयेमः संयेमिथ संयेमथुः संयेम संययाम संययम संयेमिव संयेमिम सम्यक् ततः लुटि संयन्ता संयन्तारौ संयन्तारः संयन्तासि संयन्तास्थः संयन्तास्थ संयन्तास्मि संयन्तास्वः संयन्तास्मः लुटि संयस्यति संयस्यतः संयस्यन्ति संयस्यसि संयस्यतः संयस्यतः संयस्यामि संयस्यावः संयस्यामः अनिट् अस्ति खलु धातुः अतः लोटि संयच्छतु संयच्छतात् संयच्छतां संयच्छन्तु संयच्छ संयच्छतात् संयच्छतं संयच्छता संयच्छानि संयच्छाव संयच्छाम लङि समयच्छत् समयच्छतां समयच्छन् समयच्छः समयच्छतं समयच्छत समयच्छं समयच्छाव समयच्छाम विधिनि संयच्छेत् संयच्छेतां संयच्छेयुः संयच्छेः संयच्छेतं संयच्छेत संयच्छेयन् संयच्छेव संयच्छेम आशिलिङि संयम्यात् संयम्यास्तां संयम्यासुः संयम्याः संयम्यास्तं संयम्यास्त संयम्यासं संयम्यास्व संयम्यास्म लुङि समयंसीत् समयंसिष्टां समयंसिषुः समयंसीः समयंसिष्टं समयंसिष्ट समयंसिषं समयंसिष्व समयंसिष्म लृङि समयंस्यत् समयंस्यतां समयंस्यन् समयंस्यः समयंस्यतं समयंस्यत समयंस्यं समयंस्याव समयंस्याम इति इमानि अत्र रूपाणि भवन्ति। अग्रिमं पाठं अग्रिमं सूत्रं वयं पठामः। अस्मिन् सूत्रे तावानेव विशेषः प्रवृत्तः अभूत्। सूत्रम् अग्रे उच्यते मूले व्याख्यायाञ्च अनुपसर्गाज्ञः इति। एतत् सूत्रं तत्र अस्माभिः
पूर्वमपि पठितं, परन्तु अनुवृत्तिभेदकारणात् तत्र सूत्रार्थे अपि भेदः अत्र अस्माभिः द्रष्टव्यः। नैव पूर्वं तु अनुपसर्गाद् वा इति पठितं खलु। तत्र तु क्रमधातोः विषये विशेषः आसीत्। अधुना यत् सूत्रमस्ति तत् अनुपसर्गाज्ञः इति वर्तते। अस्तु, तत्र अनुपसर्गात् इति पञ्चम्यन्तं भवति। न उपसर्गः अनुपसर्गः न अविद्यमानः उपसर्गः यस्य सः अनुपसर्गः, तस्मात् अनुपसर्गात्। पञ्चमी विभक्तेः एकवचनं। ज्ञः इत्यपि पञ्चमी विभक्तेः एकवचनमेव भवति। अनुदात्तं इत आत्मनेपदम् इत्यस्मात् सूत्रात् प्रकृते आत्मनेपदम् इति अनुवर्तते। सम्यक्। अतः सूत्रार्थः अत्र द्रष्टव्यः। मूले सूत्रार्थः नोक्तः, स्वतः एव स्पष्टता भविष्यति इति कृत्वा तत्र कथयति अनुपसर्गात्, व्याख्याता कथयति अर्थम् अनुपसर्गात् ज्ञाधातोः आत्मनेपदमित्यर्थः। कथयति अकर्मकाच्च इत्येव सिद्धे सकर्मकार्थमिदं तदाह गान् जानीते इति। गान् जानीते अत्र उपसर्गः नास्ति, अतः ज्ञाधातोः आत्मनेपदत्वमेव। एवं खलु। तत्र गां जानीते, गां गोः परिचयम् आवहति इति भावः। तत्र ज्ञाधातोः तत्र जानीते, जानाते, जानते इत्यादीनि रूपाणि अस्माभिः पूर्वम् उक्तानि एव सन्ति। अतः पुनः इमानि रूपाणि वक्तव्यानि इति नास्ति। समीचीनं। यतः क्रियादिस्थः अयं धातुः भवति। अग्रे उच्यते अनुपसर्गात् किं स्वर्गं लोकं न प्रजानाति। अत्र उपसर्गः वर्तते, अतः आत्मनेपदत्वं न भवति, परस्मैपदत्वं भवति इति भावः। परस्मैपदप्रत्ययः भवति। प्रउपसर्गपूर्वकात् तु ज्ञाधातोः रूपाणि वदामः। तत्र प्रजानाति, प्रजानीतः, प्रजानन्ति, प्रजानासि, प्रजानीतः, प्रजानीतः, प्रजानामि, प्रजानावः, प्रजानीवः, प्रजानीमः। लिटि प्रजज्ञं, प्रजज्ञतुः, प्रजज्ञुः, प्रजज्ञाथ, प्रजज्ञिथ, प्रजज्ञथुः, प्रजज्ञ, प्रजज्ञौ, प्रजज्ञीव, प्रजज्ञिम। लुटि प्रज्ञाता, प्रज्ञातारौ, प्रज्ञातारः, प्रज्ञातासि, प्रज्ञातास्थः, प्रज्ञातास्थः, प्रज्ञातास्मि, प्रज्ञातास्वः, प्रज्ञातास्मः। लृटि प्रज्ञास्यति, प्रज्ञास्यतः, प्रज्ञास्यन्ति, प्रज्ञास्यसि, प्रज्ञास्यथः, प्रज्ञास्यथः, प्रज्ञास्यामि, प्रज्ञास्यावः, प्रज्ञास्यामः। लोटि प्रजानातु, प्रजानीतात्, प्रजानीतां, प्रजानन्तु, प्रजानीः, प्रजानीतात्, प्रजानीतं, प्रजानीत, प्रजानानि, प्रजानाव, प्रजानाम। लङि प्राजानात्, प्राजानीतां, प्राजानन्, प्राजानाः, प्राजानीतं, प्राजानीत, प्राजानां, प्राजानीव, प्राजानीम। विधिलिङि प्रजानीयात्, प्रजानीयातां, प्रजानीयुः, प्रजानीयाः, प्रजानीयातं, प्रजानीयात, प्रजानीयां, प्रजानीयाव, प्रजानीयाम। आशीर्लिङि प्रज्ञेयात्, प्रज्ञेयात्, प्रज्ञेयास्तां, प्रज्ञेयासुः, प्रज्ञेयाः, प्रज्ञेयास्तं, प्रज्ञेयास्त, प्रज्ञेयासं, प्रज्ञेयास्व, प्रज्ञेयास्म। लुङि प्राज्ञासीत्, प्राज्ञासिष्टां, प्राज्ञासिषुः, प्राज्ञासीः, प्राज्ञासिष्टं, प्राज्ञासिष्ट, प्राज्ञासिषं, प्राज्ञासिष्व, प्राज्ञासिष्म। लृङि प्राज्ञास्यत्, प्राज्ञास्यतां, प्राज्ञास्यन्, प्राज्ञास्यः, प्राज्ञास्यतं, प्राज्ञास्यत, प्राज्ञास्यं, प्राज्ञास्याव, प्राज्ञास्याम इति इमानि अत्र रूपाणि भवन्ति। अधुना अग्रे भट्टिकाव्यस्य कस्यचन प्रयोगस्य साधुत्वविमर्शः क्रियमाणः वर्तते। तत् पश्यामः। कथमिति मूले द्रष्टव्यं। कथं तर्हि भट्टिः इत्थं नृपः
पूर्वम् अवालुलोचे ततो अनुजज्ञे गमनं सुतस्य इति कर्मणि लिट्। कर्मणि लिट् अत्र कुतः कथं वा अत्र प्रयुज्यते नाम अत्र आपत्तिः का इति द्रष्टव्यम्। कथयति अनुपूर्वकस्य अनुमत्यर्थकस्य ज्ञाधातोः उपसर्गपूर्वकतया प्रकृतसूत्रस्य अप्रवृत्तेः यतः अनुपसर्गादेव तत्र ज्ञाधातोः आत्मनेपदत्वं वक्तव्यम्। अत्र तु उपसर्गः पूर्वमस्ति खलु अनु इति। कथयति सूत्रस्य अप्रवृत्तेः सकर्मकतया अकर्मकाच्च इत्यस्य अप्रवृत्तेः अनुजज्ञे इति कथमात्मनेपदमित्यर्थः। नाम अकर्मकाच्च इत्यनेनापि न सिद्ध्यति, अनुपसर्गपूर्वकत्वं वर्तते कृत्वा अनुपसर्गाज्ञः इत्यनेनापि न सिद्ध्यति। किम् आत्मनेपदविधानं सम्यक् न। वस्तुतः मूले तु कथं तर्हि भट्टिः इत्थं नृपः पूर्वम् अवालुलोचे ततोऽनुजज्ञे गमनं सुतस्य इति एतावत् इति एतदनन्तरं प्रश्नवाचकचिह्नं तत्र स्थापयामः चेत् सौकर्येण बोधः भवति। यतः कर्मणि लिट् इति समाधाने वर्तते। इति एतावत्पर्यन्तं शङ्का अथवा पूर्वपक्षः अस्ति इति अवगन्तव्यम्। एवं खलु? तर्हि तत्र उच्यते कर्मणि लिट् एष नाम अत्र कर्मणि लिट् लकारः वर्तते इति भावः। समाधानम् उच्यमानं वर्तते। न कर्तरि लिट् अयं नास्ति। कथयति नृपेण इति विपरिणामः। तद् व्याख्याता कथयति समाधत्ते कर्मणि लिट् इति तथा च भावकर्मणोः इति आत्मनेपदमिति भावः सुतस्य गमनम् अनुज्ञातमित्यर्थः फलति। अग्रे कथयति नन्वेवं सति नृपः इति प्रथमान्तस्य कथम् इह अन्वयः इत्यतः आह नृपेण इति विपरिणामः। नाम मूले पश्यन्तु खलु तत्र अस्ति खलु नृपः अनुजज्ञे। नृपः अवालुलोचे इति तु अवगम्यते। नृपः अनुजज्ञे इति प्रयोगस्य साधुत्वं कथं वा न वा? नृपः पठ्यते, नृपः भूयते, नृपः गम्यते, नृपः क्रियते इत्यादयः प्रयोगाः साधवः किम्? यदि नृपः तत्र कर्तृभूतः तर्हि। नृपः यदि कर्मभूतः तदा तु क्लेशः एव नास्ति, तदा चिन्ता नास्ति। एवं खलु? अतः यदि कर्मणि अयं लिट् लकारः वर्तते, कर्मणि अयं लकारः वर्तते, तर्हि अस्य सङ्गतिः कथं? यतः सूत्रे प्रयोगे तु भट्टिकाव्ये तु अत्र नृपः इत्येव खलु दृश्यमानं वर्तते वा न वा? नृपः इत्येतस्य एव दर्शने सति प्रकृते कथं वा रूपाणि वक्तुं शक्यन्ते वा न वा? तत्र ज्ञा धातुः अवबोधनार्थकः, तस्य भावकर्मणोः रूपाणि यदि पश्येम, लटि लटि ज्ञायते, ज्ञायेते, ज्ञायन्ते एवं भवन्ति। लिटि अनुजज्ञे, लिटि जज्ञे, जज्ञाते, जज्ञिरे इति तत्र अनुपसर्गः अत्र योजितः वर्तते, तावदेव। एवं खलु? तर्हि तदेव नाम नृपः इति प्रथमान्तमस्ति, तस्यैव उपायः उच्यमानः अस्ति। किं? नृपेण विपरिणामः। व्याख्याता तत्र कथयति, पूर्वपक्ष उपस्थापितः खलु व्याख्याता, किं नन्वेवं सति नृपः इति प्रथमान्तस्य कथं यः अन्वयः इत्यतः नृपेण विपरिणामः इति कथयति। कथं विपरिणामः इति कथयति। अवालुलोचे इत्यत्र अन्वितं नृपः इति प्रथमान्तं तृतीयया विपरिणमितम्
अत्र अनुषज्यते इत्यर्थः। काव्येषु एषा व्यवस्था भवति। एवं खलु? यद्यपि विभक्तिविपरिणाम नाम अनुवृत्त्या पदेषु विद्यमानविभक्तेः विपरिणामं कृत्वा अनुवर्तनस्वीकारः अस्माकं वैयाकरणानां न नूतनः। एवं खलु? परन्तु काव्येषु अपि तथा भवति। अतः कथम् अतीव युक्त्या अत्र आत्मनेपदसिद्धिरपि कृता, कवेः प्रयोगस्य अपि रक्षणं कृतं। कवेः प्रयोगः तत्र अनुजज्ञे इति, नाम अत्र कर्मणि लिट् भवति, भावकर्मणः इत्यनेन आत्मनेपदं भवत्येव। तत्र अनुपसर्गाज्ञः इत्यनेन अथवा अकर्मकाच्च इत्यनेन न सिद्धं चेदपि क्लेशः नास्ति। अपि च तादृशी युक्तिः प्रदर्शिता या प्राबल्यं भजते, तत्र क्लेशः एव नास्ति। एवं खलु? अतः प्रकृते भावकर्मणोः इदानीं क्षन्तव्यं, कर्मणि लिटि नाम कर्मणि लिटः अत्र रूपम् अनुजज्ञे, परन्तु अन्यानि अपि सर्वाणि रूपाणि अत्र वयं कथयामः। प्रसङ्गः ज्ञाधातोः वर्तते इति कृत्वा ज्ञाधातोः एव रूपाणि अत्र उच्यमानानि सन्ति। तत्र लोच धातोः प्रसङ्गः नास्ति इति कृत्वा तस्य रूपाणि तु न वदामः। सम्यक्। तत्र लटि ज्ञायते नैव अनु इत्यपि स्वीकृतं खलु? अनुज्ञायते, अनुज्ञायेते, अनुज्ञायन्ते, अनुज्ञायसे, अनुज्ञायेथे, अनुज्ञायध्वे, अनुज्ञाये, अनुज्ञायावहे, अनुज्ञायामहे। लिटि अनुजज्ञे, अनुजज्ञाते, अनुजज्ञिरे, अनुजज्ञिषे, अनुजज्ञाथे, अनुजज्ञिध्वे, अनुजज्ञे, अनुजज्ञिवहे, अनुजज्ञिमहे। सम्यक्। लुटि अनुज्ञायिता, अनुज्ञायितारौ, अनुज्ञायितारः, अनुज्ञायितासे, अनुज्ञायितासाथे, अनुज्ञायिताध्वे, अनुज्ञायिताहे, अनुज्ञायितास्वहे, अनुज्ञायितास्महे। एवं किल? अत्र इड्विकल्पः भवति। पक्षे अनुज्ञाता, अनुज्ञातारौ, अनुज्ञातारः, अनुज्ञातासे, अनुज्ञातासाथे, अनुज्ञाताध्वे, अनुज्ञाताहे, अनुज्ञातास्वहे, अनुज्ञातास्महे। लृटि अनुज्ञायिष्यते, अनुज्ञायिष्येते, अनुज्ञायिष्यन्ते, अनुज्ञायिष्यसे, अनुज्ञायिष्येथे, अनुज्ञायिष्यध्वे, अनुज्ञायिष्ये, अनुज्ञायिष्यावहे, अनुज्ञायिष्यामहे। इडभावपक्षे अनुज्ञास्यते, अनुज्ञास्येते, अनुज्ञास्यन्ते, अनुज्ञास्यसे, अनुज्ञास्येथे, अनुज्ञास्यध्वे, अनुज्ञास्ये, अनुज्ञास्यावहे, अनुज्ञास्यामहे। लोटि अनुज्ञायताम्, अनुज्ञायेताम्, अनुज्ञायन्ताम्, अनुज्ञायस्व, अनुज्ञायेथाम्, अनुज्ञायध्वम्, अनुज्ञायै, अनुज्ञायावहै, अनुज्ञायामहै। लङि अन्वज्ञायत, अन्वज्ञायेताम्, अन्वज्ञायन्त, अन्वज्ञायथाः, अन्वज्ञायेथाम्, अन्वज्ञायध्वम्, अन्वज्ञाये, अन्वज्ञायावहि, अन्वज्ञायामहि। विधिलिङि अनुज्ञायेत, अनुज्ञायेयाताम्, अनुज्ञायेथाः, अनुज्ञायेयाथाम्, अनुज्ञायेध्वम्, अनुज्ञायेय, अनुज्ञायेवहि, अनुज्ञायेमहि। आशीर्लिङि अनुज्ञायीष्ट, अनुज्ञायीया क्षन्तव्यः अनुज्ञायीशीष्ट, अनुज्ञायीषीयास्ताम्, अनुज्ञायीषीरन्, अनुज्ञायीषीष्ठाः, अनुज्ञायीषीयास्ताम्, अनुज्ञायीषीढ्वम्, अनुज्ञायीषीय, अनुज्ञायीषीवहि, अनुज्ञायीषीमहि। लुङि अन्वज्ञायी, अन्वज्ञायिषाताम्, अन्वज्ञायिषत, अन्वज्ञायिष्ठाः, अन्वज्ञायिषाथाम्, अन्वज्ञायिढ्वम्, अन्वज्ञायिषि, अन्वज्ञायिष्वहि, अन्वज्ञायिष्महि। लृङि अन्वज्ञायिष्यत, अन्वज्ञायिष्येताम्, अन्वज्ञायिष्यन्त, अन्वज्ञायिष्यथाः, अन्वज्ञायिष्येथाम्, अन्वज्ञायिष्यध्वम्, अन्वज्ञायिष्ये, अन्वज्ञायिष्यावहि, अन्वज्ञायिष्यामहि। अत्र इडभावपक्षे अन्वज्ञास्यत, अन्वज्ञास्येताम्, अन्वज्ञास्यन्त, अन्वज्ञास्यथाः, अन्वज्ञास्येथाम्, अन्वज्ञास्यध्वम्, अन्वज्ञास्ये, अन्वज्ञास्यावहि, अन्वज्ञास्यामहि इति इमानि अत्र रूपाणि भवन्ति। एतत् सूत्रगतः च विशेषः अपि अत्र सम्पन्नः भवति, अनुपसर्गाज्ञः इति। अग्रे सूत्रम् इदानीम् अन्तिमं सूत्रम् आत्मनेपदप्रकरणस्यास्य वर्तते। एतत् सूत्रं वयम् अग्रिमे पाठे पठिष्यामः। अन्तिमः पाठः च अग्रिमः पाठः अस्य प्रकरणस्य भविष्यति। ततः परं वयम् अग्रिमप्रकरणे प्रवेक्ष्यामः।
अद्यतनपाठः तावदत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहरदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च आत्मनेपदप्रकरणस्यास्य अस्माकं क्रमे एषः एकविंशतितमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।